ओम प्रथम चरित्रस्य ब्रह्मा ऋषि महाकाली देवता गायत्री छंदः नंदा शक्तिः रक्तदंतिका बीजम् अग्निस्तत्त्वं ऋग्वेदः स्वरूपं महाकाले प्रीत्यर्थे प्रथम चरित्र जपे विनियोगः खड्गं चक्रगदेषु चापपरिघां शूलं भुसुण्डिं शिरः शङ्खं सन्दधतिं करे स्त्रीणीनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमासि पाददशकां सेवे महाकालिकां यामास्त्वत्स्वपिते हरो कमलजो हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकाय ॐ ङीं मार्कण्डेय उवाच सावर्णः सूर्यतन्यो यो मनुः कथ्यतेष्टभः निशामैतदुत्पत्तिं विस्तराद् गततो मम महामायानुभावेन यथा मन्वन्तराधिप स बभूव महाभागः सावर्णिस्तनयोरवे स्वारोचिसिन्तरे पूर्वं चैत्रवंशसमुद्भव सुरथो नाम राजा भूत् समस्ते क्षितिमण्डले तस्य पाल्यतः सम्यक् प्रयाः पुत्राणि वौरुषान् बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा तस्य तैरभवद्युद्धम् अतिप्रबलदण्डिनः न्यूनैरपि शतैर्युद्धे कोला विध्वंसविरजितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् अक्रान्तः स महाभागस्तैस्तदा प्रबलार्भिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः पौषो बलं चाभृतं तत्रापि स्वपुरे ततो मृगव्याजेन हृदस्याम्यः स भूपतिः एकाकी हरिमारुह्य जगाम गहनं वनं स तत्र श्रममद्राक्षे द्विवर्यस्य मेधसः प्रशान्तस्वापदाकृण्यं मुनिशिष्योपशोभितं तस्थौ कञ्चित् सकालं च मुनिना तेन सत्कृतः इतश्चेत् विचरन् तस्मिन् मुनिवराश्रमे सोचिन्तयत्तदा तत्तरं मुक्त्वा कृष्णचैतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भिर्तेस्तेद सर्वित्ते धर्मतः पाल्यते न वा न जाने स्वप्रधानो मे सूरहस्ति सदा मदः मम वैरिव संयात कानुभोगानुलप्सते ये ममानुगता नित्यं प्रसादधनभोजने अनुव्रतं ध्रुवन्तीद्या कुर्वन्त्यमहीभृताम् असम्यक् बेशीलस्ते कुर्वद्भिः सततं वयं सञ्चितः सोति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सत्तं चिन्तयामास पार्थिव तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श स पृष्टस्तेन कस्त्वं भो हेतुश्चागमनेत्रकः सशोकैव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकरणवचस्तस्या भूपतेः प्रणयोदितं प्रत्युवाच स तं वैश्यः प्राश्रयावन्तो नृपं वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभादुसाधवे विहीनैश्च धनेदारैः पुत्रैरादाय मे धनं मनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धवे सोऽहं न वेद्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थिता किं नु तेषां गृहे क्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्ताः दुर्वृत्ताः किं नु मे सुताः राजोवाच येर्निरस्ते भवावलुब्धे पुत्रदारादिवर्धने तेषु किं भवता स्नेहः मनुवत्नाति मानसं वैश्यवाच एवमेतद्यथा प्राह भग्मन् अस्मद्गतं वचः किं करोमि न वदनाति मम निष्ठुरतां मनः यैः सत्यजप्रतस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दिं च हार्दित्वे स्वे स्वमेव नः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवणं चित्तं विगुढेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दोर्मनस्यं च जायते करोमि किञ्जन्मने स्वप्रतिषु निष्ठुरं मार्कण्डे उवाच ततस्तो सहित विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्यो स च पार्थिव सत्तमः कृत्वा तूतो यथा न्यायं यथार्हं तेन संविदम् उपविष्टो कथाकाशीर्चक्रतुर्वस्य पार्थिवो राजोवाच भगवन्स्त्वामहं पृष्टुमिच्छाम्येकं वदस्व तत् दुःखाय न मे मनसा सा चित्ताय ततं विना मम त्वं गतराज्यस्य राजङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च निकृतः पुत्रैर्दारैर्भृत्यथोञ्जितः स्वजनैः सक्तस्ते सुहार्दि तथाप्यते एवमेष तथाहं च द्वाप्यन्तो दुःखितो दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसो तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जनतोर्विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्ध प्राणिनः केचिद्रात्रा बन्धस्तथा परे
केचिद्दिवा तथा रात्रो प्राणिनस्तुल्यदृष्टया ज्ञानिनो मनुजाः सत्यं किं तु तेन हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षी मृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्य तथोभये ज्ञानेऽपि सति पशयेतान् पतङ्गान् चावन्वचञ्जसु कर्णमोक्षादितान् मोहात् पीड्यमानानपि क्षुधा मानुषा मनुजो व्याघ्रा साभिलाषाः सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतां किं न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातिता महामाया प्रभावेण संसार स्थितिकारिण तन्नात्र विस्मयः कार्यो योग निद्रा जगत्पते महामाया हरश्चैषा तय सम्मोहिते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृजते विश्वं जगदैश्च चराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् काहि सा देवी महामायेति यां भवान् ब्रवीत कथमुत्पन्ना सा कर्मास्याश्च किं द्विजा यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि ततो ब्रह्मविदम्बर ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्यापभिधीयते योगनिद्रां यदा विष्णुर्जगत्ये कारणविकृते अस्तिरिशेषमभजत् कल्पान्ते भगवान् प्रभु तदा दावशुरो विख्यातो मधुकैटभो विष्णुकर्णमलोद्भूतो हन्तुं ब्रह्माण्डमुद्यतो सानाभिकमले विष्णुः स्थितो ब्रह्मा प्रजापति तुष्टावतावसुरोचोग्रं प्रसुप्तं च जनार्दनं तुष्टावयोगनिद्रां तामेकाग्रहृदयस्थिता विबोधनार्थाय हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभो ब्रह्म उवाच तं स्वाहा तं सुधा तं हि वसत्कारः सुरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुचार्या विशेषता त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयेतत् धार्यते विश्वं त्वयेतत् सृज्यते जगत् त्वयेतत् पाल्यते देवे तमत्सन्ते च सर्वदा विसृष्टौ सृष्टिरूपा तं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महासुरी प्राकृतिश्चं च सर्वस्य गुणत्रय विभावनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा तं सृष्टम् ईश्वरीत्वं हृष्टं बुद्धिर्बोधलक्षण लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः शान्तिरेव च खड्गनी शूलिनी घोरा गदिनी चक्रिणी तथा शंखनी चापणी बाण भसुंडी परिघायुधा सौम्या सौम्यतरा शेषा सौम्येभ्यस्तति सुंदरी परापराणां परमा त्वमेव परमेश्वरी यत्किंचित् क्वचित् वस्तु सद्सद्वाखिलात्मके तस्य सर्वस्य या शक्तिः सा त्वं किमस्तु विषे तदा यया त्वया जगत्स्रष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावसंनीतः कस्तां स्तोतुमहेश्वर विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतो तस्वां कः स्तोतुं शक्तिमान् भवेत् स्वात्वं मित्थं प्रभावयः सरुर्दारैर्देवि संस्तुता मोहयेतो दुराधर्षा वसुरो मधुकैटभो प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रेतामस्या हन्तुमेतो महासुरो ऋषिरुवाच एवं तदा तदा देवी तामसी तत्र वेधसा विष्णुः प्रबोधनार्थाय निहन्तुं मधुकैटभो नेत्रास्य नासिका बाहु हृदयेभ्यस्तथोरसा निर्गम्य दर्शनो तस्थो ब्रह्मणो व्यक्तजन्मन उत्तस्थो च जगन्नाथस्तया मुक्तो जनार्दन एकार्णवेहिषियना ततः स ददृशोचतो मधुकैटभो दुरात्मानावतिवीर्यपराक्रमो क्रोधरत्ते क्षणावत्तं ब्रह्माण्डं जनितोद्यमो समुत्थाय तस्ताभ्यां युविधे भगवान् हरिः पंचवर्षसहस्राणि बाहु प्रहरणो बहु तावप्यतिबलोन्मत्तो महामाया विमोहितो उत्तवन्तो वरोस्मत्तो भ्रीयतामिति केशवं श्रीभगवान् उवाच भवेतामद्य मे दुष्टो मम वध्या विभावति किमन्येन वरेणात एता वृद्धिवृतं मम ऋषिरुवाच वाञ्छिताभ्यामिति तदा सर्वमापोमयं जगत्
विलोक्यताभ्यं गतितो भगवान् कमलेक्षण आवं जहिन यत्रोर्वि सलिलेन परिप्लुता ऋषिरुवाच तथेति युक्ता भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण मेच्छिन्ने जघने सरसीतयो एवमेष समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ॐ ऐं जय जय श्री मार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये प्रथमो श्रीमा जगदम्बार्पणमस्तु।